उपानुवाक्यमाशुमग्निञ्चिन्वानः। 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 कमग्निञ्चिनुते। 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 उपानुवाक्यमाशुमग्निञ्चिन्वानः। कमग्निञ्चिनुते। उपानुवाक्यमाशुमग्निञ्चिन्वानः। कमग्निञ्चिनुते। उपानुवाक्यमाशुमग्निञ्चिन्वानः। कमग्निञ्चिनुते। इममारुण। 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 केतुकमग्निञ्चिन्वान इति। केतुकमग्निञ्चिन्वान इति। केतुकमग्निञ्चिन्वान इति। केतुकमग्निञ्चिन्वान इति। केतुकमग्निञ्चिन्वान इति। केतुकमग्निञ्चिन्वान इति। इममारुण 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 केतुकमग्निञ्चिन्वान इति। वृषा वा अग्निः। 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 वृषा वा अग्निः वृषा वा अग्निः वृषा वा अग्निः। हिमवारुणकेतुकमग्निं चिन्वान इति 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 वृषा वा अग्निः। उपानुवाक्यमाशुमग्निं चिन्वानः कमग्निं चिनुते। हिमवारुणकेतुकमग्निं चिन्वान इति वृषा वा अग्निः। वृषाणौ सर्गस्फालयेत् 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 वृषाणौ सर्गस्फालयेत्। हन्येदास्य यज्ञः हन्येतास्य यज्ञः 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 हन्येदास्य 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 यज्ञः। वृषाणौ सर्गस्फालयेत् हन्येदास्य यज्ञः वृषाणौ सर्गस्फालयेत् हन्येदास्य यज्ञः वृषाणौ सर्गस्फालयेत् हन्येदास्य यज्ञः। तस्मान्नानुषज्यः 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 तस्मान्नानुषज्यः। सोत्तरवेदिषु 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 क्रतुषु चिन्वीत क्रतुषु चिन्वीत क्रतुषु चिन्वीत। प्रजाकामश्चिन्वीत। उत्तरवेद्याकः यज्ञश्चीयते प्रजाकामश्चिन्वीत। उभानुवाक्यमाशुमग्निञ्चिन्वानः कमग्निञ्चिनुते। इममारुणकेतुकमग्निञ्चिन्वान इति। वृषा वा अग्निः। वृषाणौ सर्गस्वालये। अन्येतास्य यज्ञः। तस्मानानुषज्यः। सोत्तरवेदिषु क्रतुषु चिन्वीत। उत्तरवेद्यागः यज्ञश्चीयते प्रजाकामश्चिन्वीत। उपानुवाक्यमाशुमग्निञ्चिन्वानः कमग्निञ्चिनुते। इममारुणकेतुकमग्निञ्चिन्वान इति। वृषा वा अग्निः। वृषाणौ सर्गस्फालयेत्। हन्येदास्य यज्ञः। तस्मानानुषज्यः। उत्तरवेदिषु क्रतुषु चिन्वीत। उत्तरवेद्यागः यज्ञश्चीयते प्रजाकामश्चिन्वीत। उपानुवाक्यमाशुमग्निञ्चिन्वानः कमग्निञ्चिनुते। इममारुणकेतुकमग्निञ्चिन्वान इति। वृषा वा अग्निः। वृषाणौ सर्गस्फालयेत्। हन्येदास्य यज्ञः। तस्मानानुषज्यः। सोत्तरवेदिषु क्रतुषु चिन्वीत। उत्तरवेद्यागः यज्ञश्चीयते प्रजाकामश्चिन्वीत। ॐ शान्तिः शान्तिः शान्तिः।